त्रैगुण्यवर्जितः परं लोकस्य सृष्टि इति त्रयाख्यं कर्म करोति। सृष्टिस्थितिलयरूपकर्मकरणाय सः एक एव परमात्मा हरि निरिञ्च हारा इति संज्ञाः प्राप्नुमः। हरिरूपेण सत्त्वसम्बन्धी सन् लोकस्य पालनं, हिरण्यगर्भरूपेण रजस्सम्बन्धी सन् लोकस्य सृष्टिं, हररूपेण तमस्सम्बन्धी सन् लोकस्य लयं च करोति। येषु त्रिषु मूर्तिषु सत्त्वतनुः महाविष्णुः नारायणः। तस्मिन् सत्त्वतनौ श्रेयांसि नृणां भवति। एकः श्लोकः अस्माभिः पूर्वं पाठितः। अद्य सत्त्वरजस्तमसां गुणानां तारतम्यद्योतकः श्लोकः अस्ति। पार्थिवात् दारुणो धूमः तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम्। तमसः रजः श्रेष्ठं, रजोगुणात् सत्त्वगुणः श्रेष्ठः। एवं गुणेषु तारतम्यं वर्तते। किमर्थमिति चेत् तमोगुणेन अज्ञानं जायते, रजोगुणेन संशयो जायते, सत्त्वगुणेन तत्त्वनिश्चयो जायते। एवं तमोगुणः अधः नयति, सत्त्वगुणः ऊर्ध्वं नयति, रजस्तावत् किञ्चिदूर्ध्वं नयति अधोनयनाय, किञ्चित् अधः नयति पुनरूर्ध्वनयनाय। एवं ऊर्ध्वम् अधः इति परिवर्तनं कारयति। येषु गुणेषु सत्त्वगुणस्य श्रेष्ठत्वं ज्ञायते। तद्यथा अग्नेः प्रज्वलने सति तत्र वस्तुत्रयं दृश्यते। एकम् इन्धनम्, अपरं वह्निः, तृतीयः धूमः। यदा एकं दारु प्रज्वलितं भवति तत्र एतत्त्रयं भवति। एकं दारु, एकः वह्निः, अपरः धूमः। एतत् त्रितयं सत्त्वरजस्तमसां निदर्शनं भवति। तत्र वह्निः सत्त्वस्य निदर्शनं, धूमः रजसः, दारु नाम काष्ठः, सः तमसः निदर्शनम्। दारु किं करोति? दारु सर्वस्यापि प्रतिबन्धकं भवति। अग्निः प्रकाशकः भवति, धूमः संशयजनकः भवति। तद्यथा एकं वस्तु तत्र दूरे वर्तते चेत् सः दृश्यते अस्माकं, परन्तु यदि द्वारस्य पिधानं भवति, द्वारं पिहितं भवति, तदा तद्वस्तु न दृश्यते। यतः तद्दारु नाम द्वारे यद्दारु वर्तते तत् अन्यत्र विद्यमानस्य वस्तुनः ज्ञानं प्रति प्रतिबन्धकं भवति। दारु ज्ञानं प्रति प्रतिबन्धकम्। तदेव तत्र धूमः व्याप्तः वर्तते, तन्मध्ये किञ्चन वस्तु वर्तते। धूममध्ये तद्वस्तु स्पष्टं न दृश्यते। तत्र विद्यमानः मनुष्यः इति ज्ञायते। सः मनुष्यः श्रीनिवासो तथा च तत्र असस्यापि वस्तुनः स्पष्टं ज्ञानं जनयन् सः यथार्थज्ञानजनकः भवति। तद्वदेव दारुसदृशं तमः। तत् विद्यमानस्यापि वस्तुनः मध्ये दारुखण्डः यथा प्रतिबन्धकः तद्वत् ज्ञानजनने प्रतिबन्धकम्। एवं रजः धूमः यथा संशयजनकः तद्वत् रजः अपि संशयजनं करोति। सत्त्वं तावत् वह्निवत् विद्यमानं वस्तु स्पष्टं प्रकाशते।
अपि च दारु धूम वन्योः मध्ये वह्नीनां मध्ये वह्निः निरन्तरम् ऊर्ध्वं गच्छति। यदि वयं दारुखण्डम् अधः क्षिपामः तर्ह्यपि तत्र ज्वाला तावत् ऊर्ध्वम् एव भवति। वह्नेः ऊर्ध्वगमनम् इति स्थितिः। धूमस्य तु न ऊर्ध्वगमनं, किन्तु ऊर्ध्वं गच्छति। किमर्थमिति चेत् अधः आगमनायैव। धूमो नाम कः? दारुमध्ये विद्यमानः जलांशः एव धूमः। आर्द्रेन्द्रसंयोगात् खलु धूमो जायते। यदि दारुमध्ये आर्द्रता नास्ति तर्हि धूमः नैव उपजायते। तत्र विद्यमान आर्द्रता एव धूमः भवति। तच्च धूमः उपरि गच्छन् मेघो भवति। मेघस्तु अधः पतित्वा जलं भवति, पुनः धूमरूपेण परिगच्छति। एवं निरन्तरं परिवर्तनशीलः भवति धूमः। राजसाः अपि जनाः स्वर्गं गच्छन्ति, अनन्तरं भुवम् आगच्छन्ति, पुनः नरकं गच्छन्ति, नरकात् भुवं, भुवं स्वर्गम्। एवं क्रमेण सञ्चारशीलाः राजसाः जनाः भवन्ति। सत्त्वं तावत् तत्र वह्निः सः ऊर्ध्वं गामि। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः, अधो गच्छन्ति तामसाः इति गीतायां श्रीकृष्णोक्तक्रमेण सत्त्वस्य ऊर्ध्वगमनं स्वभावः, तमसः अधोगमनं स्वभावः। तत्र दारुखण्डः सः सर्वदा अधः एव गच्छति। यदि अस्माभिः उपरि प्रक्षिप्यते तर्हि ऊर्ध्वं किञ्चित् गत्वा पुनः अधः एव पतति। ऊर्ध्वगमनं तस्य स्वभावः न, अस्माकं वेगस्य प्रभावः। तथा च स्वभावः कः? अधोगमनम् एव तस्य स्वभावः। तथा च दारुखण्डः यथा अधोगमनस्वभावः तथा तमः अधः एव नयति। यथा वह्निः ऊर्ध्वगमनस्वभावः तद्वत् सत्त्वम् ऊर्ध्वं नयति। यथा रजः ऊर्ध्वम् अधः परिवर्तनशीलः तद्वद् रजोगुणः ऊर्ध्वाधोगमनं कारयति इति तेषां स्थितिः। तत्र तारतम्यं कथं? पार्थिवात् दारुणो धूमः तस्मादग्निस्त्रयीमयः। पार्थिवात् दारुणः पृथिवी सम्बन्धी भवति दारु। दारु शब्दस्य पंचमी विभक्तिः दारुणः, दारुणोः, दारुणः, दारुभ्यां, दारुभ्यः। दारुणः नाम काष्ठस्य सकाशात् इत्यर्थः। धूमः श्रेष्ठः। तस्मात् धूमात् अग्निः श्रेष्ठः। अग्नेः श्रेष्ठत्वे कारणं त्रयीमयत्वम्। त्रयीमयः नाम वेदत्रयेण होमाद्यर्थम् उपयुज्यमानः इत्यर्थः। एवमेव तमसस्तु रजः। पार्थिवात् दारुणः सकाशात् यथा धूमः श्रेष्ठः एवं तमसः सकाशात् रजोगुणः श्रेष्ठः। तस्मात् सत्त्वं यद् ब्रह्मदर्शनम्। तस्मादपि सत्त्वगुणस्य श्रेष्ठत्वं। कुतः? सत्त्वगुणः ब्रह्मदर्शनं कारयति। ब्रह्मणः दर्शनं यस्मात् तत् ब्रह्मदर्शनं। ब्रह्मणः ज्ञानं यस्मात् भवति सत्त्वाद्। अतः सत्त्वगुणः भगवद्दर्शनं कारयति इति सर्वस्मात् श्रेष्ठः। रजोगुणः तमसः सकाशात् श्रेष्ठः इति चेत् तमः तावत् अज्ञानं जनयति, रजोगुणस्तावत् किञ्चिदिव ज्ञानम्, अल्पमिव ज्ञानं जनयति इति ज्ञानात् अल्पज्ञानं वरः इति श्रेष्ठ इति न्यायेन तमसः सकाशात् रजः श्रेष्ठम् इत्यर्थः। अन्वयानुसारेण अर्थः कः? पार्थिवात् पृथिवी सम्बन्धिनः दारुणस्य सकाशात् काष्ठस्य सकाशात् धूमः श्रेष्ठः। तस्मात् धूमादपि त्रयीमयः यतः वेदत्रयेण हूयमानः यतः सः अग्निः वह्निः श्रेष्ठः। एवमेव तमसः दारु सदृशात् तमसः सकाशात् रजोगुणस्य श्रेष्ठत्वम्। तस्मात् रजोगुणस्य सकाशात् तस्मात् ब्रह्मदर्शनं भवति। सत्त्वगुणस्य सकाशात् भगवतः दर्शनं भवति। सत्त्वगुणः श्रेष्ठः वर्तते। तथा अस्माभिः अस्मिन् श्रेष्ठे सत्त्वगुणे सर्वदा इच्छा कर्तव्या।
तादृशसत्त्वतनौ भगवती नारायणे सर्वदा दृष्टिः कर्तव्या। एवं भगवती नारायणे यदा अस्माकं दृष्टिः प्रसरति तदा वयं सत्त्वरजस्तमो गुणानां बन्धात् विमुक्ताः भवेम। भगवान् सन्तुष्टः सन् अस्मासु परमभक्तिं जनयति। तेन तु भगवतः अपरोक्षज्ञानं, परोक्षज्ञानेन च अतिशयिता भगवद्भक्तिः, या च भगवान् अस्मान् संसारबन्धात् मोचयति इति गुणत्रयस्य निरूपणम् अत्र कृतम् अस्ति। मुमुक्ष मे भेजिरे मुनयो साग्रे भगवन्तम् अधोक्षजम् त्वमेवः नेतराविह। मोक्षदाता भगवान् नारायण त्रिमुखः सर्जनं करोति, मोक्षं न ददाति। रुद्रः संहारं करोति, मोक्षं न ददाति। संहारानन्तरं पुनः सृष्टिः, सृष्टेः परं पुनः संहारः। परन्तु मोक्षदाता भगवान् नारायण। अतएव तेजिरे मुनयः, मुनयः मननशीलाः ज्ञानिनः ऋषयः गलस्वरूपं भगवन्तम् अधोक्षजम् अग्रे भेजिरे। भगवन्तं सर्वपूज्यं अधोक्षजं सर्वेन्द्रिय अगोचरं भगवन्तं नारायण अग्रे प्रप्रथमं भेजिरे भजनम् अकुर्वन्, तस्य भजनं अकुर्वन्, तस्य सेवाम् अकुर्वन् शिशेविरे इत्यर्थः। अर्थमिति चेत् शुद्धं सत्त्वं, शुद्धसत्त्वरूपी परमात्मा ब्रह्म क्षेमाय कल्पते। अस्माकं क्षेमाय, क्षेमो नाम मोक्षः, मोक्षाय कल्पते। कल्पते नाम समर्थो भवति। सत्त्वरूपी विष्णुः क्षेमाय कल्पते, मोक्षाय समर्थो भवति। इतरौ रुद्रौ यो संबन्धिनौ अत्र संसारे क्षेमाय मोक्षाय न कल्पेते, समर्थो न भवतः। तथा रुद्रो वा ब्रह्म वा क्षेमाय न कल्पेते, रजो वा तमो वा क्षेमाय न कल्पेते। तो सत्त्वं, सत्त्वरूपी परमात्मा नारायणः एव क्षेमाय मोक्षाय कल्पते। एव नारायणः मुकुन्दः। मुकुन्दः नाम मुकुं ददाति इति मुमुक्षणे इति धातुना निष्पन्नः शब्दः। मोक्षं प्रददाति इति मुकुन्दो भवति नारायण एव। भेजिरे मुनयो थाग्रे, तस्मादेव कारणात् मुनयः अग्रे भेजिरे कं भगवन्तम् अधोक्षजम्। तत्त्वं विशुद्धं खलु क्षेमाय कल्पते, न इतरौ इह। ब्रह्म रुद्र विष्णुषु त्रिषु विशुद्धं सत्त्वं नाम सत्त्वतनुः नारायणः सः एव क्षेमाय मोक्षाय कल्पते। इतरौ रजस्तमो गुणसम्बन्धिनौ रुद्रौ क्षेमाय कल्पेते। मुक्षवो घोरमूढान् त्वा भूतपतीनथ नारायणकलाः शान्ताः भजन्ति ह्यनसूयवः। इदानीं ब्रह्मणः पूजा कर्तुं युक्ता, रुद्रस्यापि पूजा कर्तुं युक्ता। ब्रह्मणः रुद्रस्य च पूजा क्रियते चेत् तादृश पूजया मोक्षः न भवति, परन्तु स्वर्गादिप्राप्तिः भवति। परन्तु केचन किं कुर्वन्ति, भूतप्रेतपिशाचादिपूजां पूजया शरीः अपि न प्राप्यते। मुमुक्षवः मोक्षम् इच्छन्ति तादृशाः जनाः मोक्षेच्छावन्तः मुमुक्षवः भवन्ति। ज्ञानेच्छावन्तः यथा जिज्ञासवः, श्रवणेच्छावन्तः यथा शुश्रूषवः, तथा मोक्षेच्छावन्तः मुमुक्षवः। मोक्षस्य इच्छा मुमुक्षा, मोक्षम् इच्छुः मुमुक्षुः,
मोक्षम् इच्छवः मोक्षवः ते घोरमूढान् भूतपतीन् हित्वा भूतपतयः भूतप्रेतपिशाचादयः भूतानां पतयः तु घोरमूढाः घोराः कुतः तेषां विद्यया अस्माकं घोरं फलम् एव लभ्यते शत्रूणां नाशः रुधिरादि वान्तिः इत्यादि वमनम् इत्यादि घोरफलप्रापकत्वात् घोराः कदा पूजा क्रियते चेत् ते अस्माकं दासाः अनुवर्तिनः भवन्ति तदा तु पूजा न क्रियते तेषां भोजनाय न दीयते तदा ते एव अस्मान् ताडयन्ति अतः एते घोराः ते मूढाः कुतः भगवतः स्वज्ञानं येषु भूतपत्यादिषु नास्ति भगवज्ञानाभावात् ते मूढाः मोहयुताः इत्यर्थः ते मांसादिकम् इच्छन्ति बलिदानेन तृप्यन्ति अत एव मूढाः तादृशं घोरमूढान् भूतपतीन् हित्वा तान् त्यक्त्वा तेषां पूजां कृत्वा कुर्वन्ति मुमुक्षवः शान्ताः सन्तः नारायणकलाः भजन्ति शान्ताः सन्तः भूतपतीन् पूजयन्ति तर्हि तत्र अशान्तिः भवति बलिदानादि पशुबलिः इत्यादिः दातव्यः शान्ताः नाम मनसि ग्रह मनोवैकल्यादिरहिताः टेन्शन् रहिताः इत्यर्थः प्रशान्ताः सन्तः असूयवः तेषु असूयारहिताः सन्तः नारायणकलाः मुमुक्षवः भजन्ति नारायणस्य कलाः इति द्वितीया विभक्ति बहुवचनं नारायणस्य अवताररूपान् इत्यर्थः कला नाम अंशः नारायणस्य कलाः नाम नारायणांशाः तान् नारायणकलाः शब्दः स्त्रियां वर्तते इति कले कलाः तां कले कलाः इति द्वितीया विभक्ति बहुवचनं कलाः इति भवति नारायणांशान् एवं ते नारायणस्य रूपाणाम् उपासनया एव मोक्षः भवति तेषां भूतपत्यादीनां भूतपतिः नाम शिविः शिवः इत्यपि अर्थः अस्ति भूतानां पतिः नाम शिवः भूतपतीन् इति बहुवचनमस्ति अतः अन्ये भूतपतयः अपि अत्र स्वीकर्तुं शास्त्रप्रभृतयः स्वीकर्तुं शक्याः अतः भूतपतीन् अथवा रुद्रः सहस्ररूपेण तिष्ठति सहस्राणि सहस्रशो ये रुद्राः अधिभूम्याम् इति रुद्राध्यायः वर्तते ईशान वामदेव सद्योजाता पुरुष अघोर इति पञ्चरूपी रुद्रः भवति एतदर्थं भूतपतीन् इति बहुवचनं दत्तं रुद्राणाम् अनेकानि रूपाणि इत्यर्थः तान् हित्वा मुमुक्षवः सन्तः नारायणकलाः भजन्ति भगवतः अवताररूपाणि ते भजन्ति इतः परं भगवतः अवताररूपाणां वर्णनं क्रियते यतः मुमुक्षुभिः अवताररूपाणि अवश्यं भजनीयानि भवन्ति इत्यभिप्रायेण अत्र अस्माभिः अद्य समाप्यते श्वः आरभ्य कश्चन क्लेशः अस्ति मम श्वः दिवसद्वयं यावत् एका परीक्षा मया कर्तव्या अस्ति अन्यैः साकम् एतदर्थं श्वः परश्वश्च पाठः कर्तुं न शक्यते परश्वः अनध्ययनमस्ति अनन्तरं किम् अस्ति श्वः नाम 24th and 25th पाठः न भवति 26th यद्यपि मम अवकाशः अस्ति परन्तु तस्मिन् दिवसे अनध्ययनमस्ति 26th 27th दिवसद्वयं यावत् अनध्ययनम् अतः इतः परं 28th अस्माकं पाठः भविष्यति इति चिन्तयामि 58th द्वितीया अस्ति द्वितीयायां पाठं कुर्मः धन्यवादः पुनः मिलामः हरे कृष्ण।